सुदधितां तारेण रुद्धां वेदत्तमनुष्वरूपां गकारः पूर्वरूपां गकारो मध्यमरूपां शान्तरूपां गन्धरोत्तररूपां नादः सन्धानं संहिता सन्धिः सैधा गणेश विद्या गणगणसे रजतगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पादमद्भुतधारणम् अभयं जवदं हस्मै विभ्राणां पूषकध्वजां रक्तं लम्बोदरं दूर्वाकर्णकम् रक्तवादितां रक्तगन्धानुदग्धां रक्तपुष्पैर्भूषितां भक्तानुकम्पितं देवं जगत्कारणमुच्यताम् आविर्भूतं च शिष्टादौ प्रकृते पुरुषात्पराम् एवं ध्यायो नित्यं च योगी योगिनां नमो व्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवजुदाय श्रीवरदमूर्तये नमो नमः।